ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। द्वन्द्वसमासप्रकरणे वयं स्मः। तत्र द्वन्द्वसमासस्य तृतीयः पाठः ह्यः प्रवृत्तः। तत्र अस्माभिः राजदन्तादिषु परम् इति सूत्रस्थः अवशिष्टः विचारः कृतः। तत्र गणसूत्रम् अथवा वार्तिकम् एकं पठितं, धर्मादिषु अनियमः। ततः परं द्वन्द्वे घि इति सूत्रं पठितं। घिसंज्ञकं द्वन्द्वे प्राक्प्रयोज्यम् इति तस्य अर्थः। अतः हरिश्च हरश्च हरिहरौ इति पठितं। ततः वार्तिकं पठितं, अनेकप्राप्तावेकत्र नियमो नियमः शेषे इति। नाम तत्र अनेकस्य घिसंज्ञकपदस्य द्वन्द्वप्राप्तौ सत्याम् एकस्य घिसंज्ञकस्य पूर्वनिपातनियमः भवति। शेषे अन्यस्मिन् घिसंज्ञकपदविषये तु पूर्वनिपातस्य विकल्पः भवति। अतः हरिगुरुहराः इत्यपि प्रयोक्तुं शक्यते, हरिहरगुरवः इत्यपि प्रयोक्तुं शक्यते। तदनन्तरम् अस्माभिः सूत्रम् आरब्धम् अजाद्यदन्तम् इति। अजाद्यदन्तम् इत्यस्य सूत्रस्य सूत्रार्थः किञ्च उदाहरणमपि दृष्टम्। द्वन्द्वे यत् अजाद्यदन्तम् भवति तस्य पूर्वनिपातः क्रियते। अतः ईश कृष्णौ इत्यनयोः शब्दयोः, ईश अपि च कृष्ण इत्यनयोः द्वयोः शब्दयोः अजाद्यदन्तः शब्दः यः वर्तते ईश, तस्य एव पूर्वनिपातः भवति। तस्य आदौ अच् अस्ति, अन्ते च अत् अस्ति, अत् अर्थात् अकारः अस्ति। अतः तस्य पूर्वनिपातः भवति ईश कृष्णौ इति। तस्मिन्नेव क्रमे अग्रे इदानीम् उच्यमानं वर्तते बहुष्वनियमः इति। भाष्यादिग्रन्थानां स्वारस्यं पुरस्कृत्य इदं वचनं ग्रन्थकारेण उच्यमानं वर्तते। काशिकाकारः अपि कथयति एतं नियमं। वार्तिकत्वेन तु न पठ्यमानं वर्तते, परन्तु अयं नियमः अस्ति, अयं सिद्धान्तः अस्ति इत्येव अवगन्तव्यम्। कः नाम बहुषु अनियमः वक्तव्यः इत्यर्थः। बहुषु केषु इति चेत् यत्र बहुषु पदेषु तत्र अजाद्यदन्तानि पदानि उपन्यस्तानि स्युः। एवं खलु? नाम यत्र यस्मिन् पदे तत्र बहूनि अजाद्यदन्तानि पदानि लब्धानि, अथवा अजाद्यदन्तं पदद्वयं लब्धं, तत्र कस्यचित् एकस्य पूर्वनिपातः भवति, अवशिष्टानां तु अनियमः भवति। अवशिष्टानाम् अजाद्यदन्तानां पदानां तु अनियमः भवति। उदाहरणाय अश्वरथेन्द्राः इति। अश्वश्च रथश्च इन्द्रश्च। अश्वरथेन्द्राः, तर्हि अत्र पश्यन्तु, अजाद्यदन्तं पदद्वयं वर्तते। एकं तु वर्तते अश्व, अजादिः अस्ति, अदन्तम् अस्ति।
द्वितीयं पदं वर्तते रथ, तत्तु अजादि नास्ति, न च अदन्तं तु अस्ति, अजादि नास्ति। तृतीयं यद् वर्तते इन्द्र, सः तत्पदम् अजादि वर्तते, अदन्तं च वर्तते। अतः तत्र कस्यचित् एकस्य अजाद्यदन्तस्य पूर्वनिपातं विधाय अवशिष्टं यत् अदन्तं वर्तते तस्य पूर्वनिपाते वा परनिपाते वा अनियमः। वस्तुतः बहुष्वनियमः इति अनेक प्राप्तौ एकत्र नियमः, अनियमः शेषे इति यत् पूर्वं वार्तिकं पठितं तस्य वार्तिकस्य एव अत्र अर्थः संक्षेपेण उक्तः वर्तते। नाम द्वन्द्वे घी इत्यस्मिन् सूत्रे यथा अनेक प्राप्तौ एकत्र नियमः अनियमः शेषे इति उक्तं तद्वदेव अत्रापि भवति इत्यर्थः। नाम अनेक प्राप्तौ, बहुषु प्राप्तौ, बहुनां प्राप्तौ सत्याम् एकत्र नियमः अन्यत्र अनियमः भवति इत्यर्थः। अतः प्रकृते अश्वशब्दस्य एकत्र पूर्वनिपातं कुर्मः अजाद्यदन्तस्य, ततः परं तत्र अपेक्षितश्चेत् इन्द्रशब्दः अपि पूर्वं प्रयोक्तुं शक्यते, नाम मध्ये प्रयोक्तुं शक्यते, अपि च रथशब्दः सर्वान्ते प्रयोक्तुं शक्यते, अथवा रथशब्दः मध्ये अपि प्रयोक्तुं शक्यते, इन्द्रशब्दः सर्वान्ते अपि प्रयोक्तुं शक्यते। नाम रथेन्द्रयोः मध्ये तत्र अनियमः पूर्वनिपातविषये, मध्ये पूर्वनिपातविषये। एवमेव यदि इन्द्रशब्दः पूर्वं प्रयुक्तः तदा अश्व अपि च रथ इत्यनयोः मिथः पूर्वनिपाते अनियमः। यथा अग्रिमम् उदाहरणम् उच्यमानं वर्तते किम्, इन्द्राश्वरथाः। अत्र इन्द्र इति शब्दस्य पूर्वनिपातः कृतः, ततः परम् अश्वरथयोः अनियमः। इन्द्राश्वरथाः इत्यपि वक्तुं शक्नुमः, इन्द्ररथाश्वाः इत्यपि वक्तुं शक्नुमः। अतः यथा पूर्वं हरिगुरुहराः इति अपि अथवा हरिहरगुरवः इति यथा पठितम् अस्माभिः, तद्वद् प्रकृते अपि अजाद्यदन्तानां विषये अपि सः एव नियमः ज्ञातव्यः इत्यर्थः। अतः बहुषु अजाद्यदन्तेषु तत्र अथवा द्वयोः अजाद्यदन्तयोः सतोः अन्यः तत्र हलाद्यदन्तः कश्चन शब्दः प्राप्तः यदि, तर्हि एकस्य अजाद्यदन्तस्य पूर्वनिपातं कृत्वा अवशिष्टानाम् अजाद्यदन्तानां हलाद्यदन्तानां च पूर्वपरनिपाते अनियमः इति अर्थः अस्ति। एवं च एतावान् विशेषः एषु उदाहरणेषु वर्तते। अग्रे अत्र वार्तिकमुच्यते। वार्तिकपठनात् पूर्वं व्याख्याता किं कथयति तत् पश्यामः। कथयति, ननु इन्द्राग्नि इत्यत्र इन्द्रश्च अग्निश्च इन्द्राग्नि इति समीचीनम्। इन्द्राग्नि इत्यत्र घित्वात्, घिसंज्ञा कस्य वर्तते इति चेत् अग्नि इत्यस्य वर्तते। केन? शेषो घ्यसखि इत्यनेन। कुतः? अस्य इकारान्तत्वं वर्तते शब्दस्य, अतः इन्द्राग्नि इत्यत्र घित्वात् अग्निशब्दस्य पूर्वनिपातः किन्न स्यात्? अग्निशब्दः यः वर्तते तस्यैव पूर्वनिपातः भवतु खलु। कुतः? द्वन्द्वे घी इति अस्ति एव। तर्हि तत्र पश्यन्तु, पदद्वयमपि अजाद्यदन्तम् अस्ति। इन्द्र इति अपि अजाद्यदन्तं वर्तते, अग्नि इत्यपि अजाद्यदन्तं वर्तते। अतः प्रकृते पूर्वनिपातविषये सूत्रद्वयस्य प्राप्तिः वर्तते। द्वन्द्वे घी इत्यस्यापि प्राप्तिः वर्तते, अजाद्यदन्तम् इत्यस्यापि प्राप्तिः वर्तते। परन्तु पदद्वयम् अपि अजाद्यदन्तम् अस्ति। उभयोः एकं तु घिसंज्ञकम् अस्ति। अतः उभयोः एकस्य विलक्षणस्य घिसंज्ञकस्य पूर्वनिपातः कुतः न स्यात्
विशेष विधि सामर्थ्यात् द्वन्द्वे घी इति सामर्थ्यात् एवं खलु। अतः एतादृश शङ्कायां जातायां तत्र वार्तिकम् उच्यते। वार्तिकं किम् अस्ति पश्यन्तु। घ्यन्तादजाद्यदन्तं विप्रतिषेधेन इति। नाम यत्र वार्तिकस्य अर्थः कः। घ्यन्तशब्देन तत्र कथयति। वार्तिकस्य पदच्छेदः आदौ द्रष्टव्यः। घ्यन्तात् पंचमी विभक्तेः एकवचनं भवति। अजाद्यदन्तं प्रथमान्तं भवति। विप्रतिषेधेन तृतीयान्तं भवति। तृतीयाविभक्तेः वचनान्तं भवति। व्याख्याता कथयति घ्यन्तशब्देन द्वन्द्वे घी इति सूत्रं विवक्षितम्। प्रकृतवार्तिके घ्यन्तशब्दः यः वर्तते तेन द्वन्द्वे घी इति सूत्रं विवक्षितम्। ल्यब्लोपे पंचमी वर्तते। ल्यब्लोपे करणाधिकरणयोश्च इति अस्माभिः वार्तिकं कारकप्रकरणे पठितमासीत्। अतः तेन वार्तिकेन अत्र पंचमी वर्तते। क्व घ्यन्तात् इति। अस्तु। घ्यन्तशब्देन द्वन्द्वे घी इति सूत्रं विवक्षितम्। अस्तु भवतु। अग्रे कथयति विप्रतिषेधसूत्रेण। विप्रतिषेधसूत्रं किं वर्तते। विप्रतिषेधे परं कार्यं तुल्यबलविरोधे सति परं कार्यं भवति इति। विप्रतिषेधसूत्रेण द्वन्द्वे घी इत्येतत् बाधित्वा अजाद्यदन्तम् इति प्रवर्तते इत्यर्थः। पूर्वं सूत्रं किं द्वन्द्वे घी, परं सूत्रं किम् अल्पाच्तरम्। क्षन्तव्यः। परं सूत्रं किं प्रकृतप्रसङ्गे परं सूत्रं किम् अजाद्यदन्तम् इति। तर्हि तत्र घिसंज्ञकस्य पूर्वनिपातार्थं द्वन्द्वे घी इत्यस्य प्राप्तिः जायमाना आसीत्। परन्तु तत्र परत्वात् तुल्यबलविरोधे सति तुल्यबलविरोधः उत्पन्नः खलु। तुल्यबलविरोधे सति परत्वात् अजाद्यदन्तम् एव प्रवर्तते। अतः इन्द्र अग्नि इत्यनयोः मध्ये इन्द्रशब्दस्य एव पूर्वनिपातः भवति। अतः इन्द्रश्च अग्निश्च इन्द्राग्नि इतरेतरयोगद्वन्द्वः अत्र वर्तते। समीचीनम्। एवं तर्हि अस्मिन् एतादृश प्रसंगेषु अस्माभिः एवं रीत्या समन्वयनं भवति कर्तव्यम्। समीचीनम्। तर्हि अत्र भवतां मनसु एका जिज्ञासा जायेत। मनस्सु का जिज्ञासा इति चेत् तत्र विप्रतिषेधे परं कार्यम् इति नियमः कृतः एव अस्ति खलु। किमर्थं घ्यन्तात् अजाद्यदन्तं विप्रतिषेधेन इति वक्तव्यम् इति चेत् तत्र द्वन्द्वे घी इति घिसंज्ञकाय शब्दाय विशेषेण अवधानं खलु कृतं। विशेषेण तत्र विधानं खलु कृतं वर्तते घिसंज्ञकं निमित्तीकृत्य। अतः प्रकृते घिसंज्ञकस्य पूर्वनिपातशङ्कायाः व्युदासाय शङ्कायाः परिहरणाय उभयमपि अजाद्यदन्तत्वं वर्तते। अतः तत्र उभयोः अपि तत्र नाम पर्यायेण प्रवृत्तिः स्यात् पूर्वनिपातसन्दर्भे। इन्द्र इत्यपि अजाद्यदन्तं वर्तते, अग्नि इत्यपि अजाद्यदन्तं वर्तते। उभयोः अपि पर्यायेण यदि प्रवृत्तिः स्यात् तर्हि तु इन्द्राग्नि इति यथा तद्वद् अग्नीन्द्रौ इत्यपि स्यात्। घिसंज्ञकस्यापि पूर्वनिपातः स्यात्। परन्तु तथा न स्यात्। घिसंज्ञकस्य द्वन्द्वे घी इति घिसंज्ञकस्य अत्र पूर्णतया बाधः एव इष्टः। कथञ्चिदपि घिसंज्ञकस्य पूर्वनिपातः न स्यात् इति कृत्वा तत्र अजाद्यदन्तम् इत्यस्य एव तत्र
विप्रतिषेधपूर्वकं विप्रतिषेधविधानमादाय तस्य एव तत्र प्रवृत्तिः स्यात् इति एतदर्थं वार्तिककारेण इदं वचनम् अत्र स्पष्टतार्थम् उक्तम्। समीचीनम्। अतः एतावान् विशेषः एतत् सूत्रगतः वर्तते। अस्तु, ततः परं वयम् इदानीम् अग्रिमं सूत्रं प्रविशन्तः स्मः। अग्रिमं सूत्रं भवति अल्पाच्तरम्। अल्पाच्तरम् कथं विग्रहः सूत्रे तत्र एकमेव पदं भवति खलु। अल्पः अच् यस्य सः अल्पाच् बहुव्रीहिः भवति। अग्रे कथयति व्याख्याता तदेव अल्पाच्तरम्। नाम अल्पः अच् यस्य सः अल्पाच् सः अल्पाच् एव अल्पाच्तरम्। अत्र तरप प्रत्ययद्वारा कश्चन विशिष्टः अर्थः न स्वीक्रियते, अपितु अल्पाच् इत्यस्य यः अर्थः वर्तते स एव अर्थः स्वीक्रियते। कुतः? यतः अत्र तरप इति प्रत्ययः यः वर्तते सः स्वार्थे वर्तते। स्वार्थो नाम स्वस्य अर्थः स्वार्थः। ततः अल्पाच् इति पदस्य यः अर्थः वर्तते स एव अर्थः अल्पाच्तरम् इत्यस्यापि वर्तते। स्वार्थे प्रत्ययाः अस्माभिः अग्रे पठिष्यन्ते। यथा बालशब्दः तस्य यः अर्थः वर्तते स एव अर्थः ततः विहितस्य स्वार्थे कप् प्रत्ययसहितस्यापि भवति। यथा बालकः, बालः बालकः, अनयोः समानः अर्थः भवति। कुतः? स्वार्थे कप् प्रत्ययस्य विधानत्वात्। अन्येपि तत्र अर्थाः भवन्ति, अज्ञातार्थः, कुत्सितार्थः, तत्सर्वं वयम् अग्रे पठिष्यामः। एवमेव प्रकृते अपि अल्पाच् इत्यस्य यः अर्थः, अस्य अर्थः कः? अल्पः अर्थात् अल्पसङ्ख्यः अच् यस्य सः अल्पाच् भवति, तदेव अल्पाच्तरम्। ननु तत्र स्वार्थे तरप प्रत्ययः तु सूत्रकारेण नोक्तः। तरप प्रत्यय विधायकं सूत्रं किं वर्तते इति चेत् तद्धितेषु पठिष्यामः। द्विवचन विभज्योपपदे तरबीयसुनौ। पूर्वं बहुषु प्रसंगेषु अस्य सूत्रस्य अस्माभिः स्मरणं कृतं वर्तते, सामान्येन अर्थः अपि दृष्टः वर्तते तत्र। एवञ्च परन्तु अस्य सूत्रस्य विस्तरेण पठनं तु तद्धितेषु भविष्यति। कस्य? द्विवचन विभज्योपपदे तरबीयसुनौ इति। तर्हि तेन सूत्रेण स्वार्थे तरप प्रत्ययः नोच्यते, एवं खलु। द्विवचन विभज्योपपदे तरबीयसुनौ इत्यनेन सूत्रेण तु तरप प्रत्ययः यः वर्तते तेन तरप इति एकः प्रत्ययः, अपरश्च इयसुन् इति प्रत्ययः विधीयते। सः प्रत्ययस्तु द्वयोः एकस्य अतिशये विभक्तव्ये चोपपदे सुप्तिङन्तौ एतौ स्तः। सुप्तिङन्तात् एतौ स्तः खलु। अतः
नाम द्वयोः मध्ये यदा कस्यचित् अतिशयेन विभागः कर्तव्यः भवति तदा तरप प्रत्ययः भवति। अतः स्वार्थे तु न उच्यते। तर्हि कथं प्रकृते स्वार्थे कथं प्रकृते एतादृशः अर्थः स्वीक्रियते? कीदृशः? यत् अल्पाच एव अल्पतरम्। स्वार्थे तु द्विवचन इत्यनेन तरप प्रत्ययः न विहितः, तर्हि अल्पाच एव अल्पतरम् अल्पाच तरम् इति अर्थः कथं स्वीकर्तुं शक्यते? तर्हि तत्र उच्यते अग्रे कथयन् अस्ति व्याख्याता, अत एव निपातनात् स्वार्थे तरप्। नाम सूत्रे निपातनात् स्वार्थे तरप् प्रत्ययः अवगन्तव्यः। सत्यम् अस्ति यत् द्विवचन विभज्योपपदे दर्वीयसुनौ इत्यनेन सूत्रेण तरप् प्रत्ययः न भवति। सत्यम् अस्ति, अङ्गीकुर्मः। परन्तु प्रकृते निपातनवशात्, प्रकृते नाम अल्पाच तरम् इत्यत्र इत्यस्मिन् सूत्रे निपातनवशात् तरपः निपातनवशात् तरपः स्वार्थे निपातनवशात् तादृशः अर्थः अस्माभिः ग्राह्यः इत्यर्थः। समीचीनम्। ततः अग्रे किं कथयति? कुत्वा भावश्च इति। अल्पाच तरम् तत्र कुत्वं प्राप्तं भवति। चकारस्य स्थाने कुत्वस्य प्राप्तिः भवति। तर्हि कुत्वं यदि स्यात् तर्हि अल्पाक्तरम् इति वक्तव्यं वस्तुतः। तथापि कुत्वं न भवति। कुतः? निपातनवशादेव। एवं खलु? श्चुत्वमपि प्राप्नोति वा? पश्यन्तु। स्तोश्चुनाश्चुः। स्तुः वर्तते तकारः, श्चुः वर्तते चकारः। अतः तकारस्य श्चुत्वेन चकारे सति अल्पाचरम् इति स्यात्। परन्तु श्चुत्वस्य प्राप्तिः यदि अस्ति तदपि निपातनवशात् अत्र वार्यते। यदि श्चुत्वं प्रबाध्य कुत्वस्य प्राप्तिः अस्ति तर्हि तु कुत्वस्यापि निपातनवशात् निवारणं भवति इति। समीचीनम्। निपातनवशात् भवतु इति विषयद्वयम् अत्र चर्चितम्। एषः विषयः प्राधान्येन बुद्धौ स्थापनीयः अधुनैव, यत् प्रकृते तरप प्रत्ययः स्वार्थिकः वर्तते। नाम अल्पाच इत्येव अर्थः अल्पाच तरम् इत्यस्यापि वर्तते। यतः अग्रे व्याख्यायां करिष्यमाणेन विचारेण सह तस्य सम्बन्धः वर्तते। अतः कः सूत्रार्थः? तत्कथयति व्याख्याता। अल्पसंख्याचकम् पदम् अल्पसंख्यः अच अस्ति यस्मिन् अथवा अल्पसंख्यः अच अस्ति यस्य तत् अल्पसंख्याचकम् बहुव्रीहिः भवति। प्रकृते शैशिकः कप् अस्ति। बहुव्रीहौ सद्यः एव शैशिकः कप् प्रत्ययः पठितः अस्ति, अतः सः श्रूयते बहु अल्पाचकम् अल्पसंख्याचकम् इति। अतः अल्पसंख्याचकं पदं द्वन्द्वे पूर्वं प्रयोज्यम् इत्यर्थः। तस्य पूर्वप्रयोगः कर्तव्यः इत्यर्थः। उदाहरति किम्? शिवकेशवौ इति। शिवश्च केशवश्च। कथं निर्णयः क्रियेत? कस्य पूर्वनिपातः स्यात्? यः कोऽपि अजाद्यदन्तत्वमपि न भजते अनयोः मध्ये, द्वन्द्वे घी इत्यनेन घिसंज्ञामपि न भजते अनयोः मध्ये, न च राजदन्तादिगणे अनयोः पाठः वर्तते। अतः कस्य प्रयोगः कर्तव्यः इति जिज्ञासायां तत्र अल्पाचतरम् उभयोः मध्ये अल्पाच संख्यकं यत् पदं वर्तते चेत् वयं पश्यामः। शिव इत्यत्र तु अच्द्वयमेव वर्तते। शकारोत्तरवर्ती इकारः, वकारोत्तरवर्ती च अकारः। एवं खलु? शिवश्च केशवश्च इत्यत्र अयं विचारः जायमानः वर्तते। केशव इत्यत्र तु त्रयः अचः सन्ति। ए अ अ।
अतः त्रयः अचः सन्तीति कृत्वा तत्र शिव इति शब्दापेक्षया अधिकाः अचः वर्तन्ते केशव इति शब्दे। अतः शिव इति इत्यस्य अल्पाच्तरत्वं भवति, अतः तस्य एव पूर्वनिपातः भवति। अतः शिवस्य एव तत्र पूर्वनिपातः, पूर्वनिपातद्वारा तस्य एव पूर्वप्रयोगः भवति, शिवकेशवौ इति। एवं खलु? तर्हि अग्रे कथयति, कश्चन विचारः उच्यमानः वर्तते। हरिहरयोः अन्यतरोत्कर्षवादस्य पाषण्डवादत्वादिति भावः। नाम हरिहरयोः अन्यतरोत्कर्षवादस्य, तत्र हरिः कः? केशवः। हरः कः? शिवः। प्रकृत उदाहरणे तयोः अन्यतरोत्कर्षवादस्य, नाम हरेः भक्ताः वदन्ति हरिः श्रेष्ठः, तत्र हरस्य भक्ताः वदन्ति हरः श्रेष्ठः। हरिहरयोः अन्यतरोत्कर्षवादस्य पाखण्डत्व, पाषण्डः नाम पाखण्डः इत्येव अर्थः। व्युत्पत्तिभेदेन एकत्र ष श्रूयते, अपरत्र ख ख इत्यपि श्रूयते। पाषण्डवादत्वात् नाम पाखण्डवादत्वात्, नाम एतादृशः पाखण्डः अस्ति लोके। हरिः श्रेष्ठः इति केचन वदन्ति, हरः श्रेष्ठः इति केचन वदन्ति। वस्तुतः तथा नास्ति। यतः यः हरिः स एव हरः, यः हरः स एव हरिः। कुतः? ईश्वरस्य एकत्वात्। पुराणेषु एतादृशाः वादाः श्रूयन्ते। नाम एषः व्याख्याता अत्र कथयन् अस्ति, तत्र अन्यतरस्य उत्कर्षस्य, नाम यः उत्कर्षयुक्तः भवति, पूज्यः भवति, तस्य पूर्वनिपातः भवति। अतः प्रकृते शिवस्य पूर्वनिपातस्य शैष्ठ्यं कैश्चित् उच्यमानं वर्तते। अतः तत्शैष्ठ्यं पुरस्कृत्य शिवशब्दस्य पूर्वनिपातार्थम् इदं सूत्रम् इति प्रतिपादयन् अस्ति एतया पङ्क्त्या। वस्तुतः तथा नास्ति। अस्मिन् एव प्रयोगे सर्वात्मना संगतिः कर्तुं शक्यते, तथा नास्ति। अयम् एषः विचारः अस्य व्याख्यातुः अस्माभिः खण्ड्यते। तत्र भवन्तः काशिकां यदि पश्यन्ति तर्हि तत्र अन्यानि अपि उदाहरणानि अस्माभिः द्रष्टुं शक्यन्ते। तत्र काशिकाकारः कानि उदाहरणानि यच्छति इति चेत् पश्यन्तु। प्लक्षन्यग्रोधौ, प्लक्षश्च न्यग्रोधश्च। प्लक्ष तत्र अचद्वयमेव अस्ति, न्यग्रोधः तत्र अचत्रयम् अस्ति। एवमेव धव खदिरपलाशाः, धव अचद्वयम् अस्ति, खदिर अचत्रयम् अस्ति, पलाशाः इत्यत्र अचत्रयम् अस्ति। अतः न्यूनः अचयः, न्यूनाच् कः यः वर्तते तस्यैव पूर्वनिपातः धव इत्यस्य। एषः यदि एवं कथयति व्याख्यातृमहोदयः, यत् हरिहरयोः अन्यतरोत्कर्षवादस्य पाखण्डवादत्वात् इति भावः। नाम एतादृशः पाखण्डः प्रसृतः अस्ति। तत्र हरिः यः अस्ति, हरः यः वर्तते तस्य भक्ताः श्रेष्ठत्वं मन्वते। अतः तस्य श्रेष्ठत्वात् तत्र शिवशब्दस्य प्रकृते पूर्वनिपातः इति तु वस्तुतः नास्ति। वस्तुतः स्थितिः अस्ति अल्पाच्तरम् इति सूत्रेण अल्पाच्कत्वं यस्य वर्तते तस्य पूर्वनिपातः भवति। तत्र पाणिनिना सूत्रकारेण शिवकेशवौ इति उदाहरणमादाय शिवशब्दस्य शैष्ठ्यत्वं लोके, शिवस्य हरस्य शैष्ठ्यत्वं लोके उच्यते इति कृत्वा तस्य पूर्वनिपातार्थं मया अल्पाच्तरमिति वक्तव्यम् इति नास्ति। सिद्धान्तविरुद्धा एषा पङ्क्तिः। एवं खलु? अतः यद्यपि अग्रे अस्माभिः अभ्यर्हितम् इति वार्तिकं पठिष्यते, तस्य वार्तिकस्य भिन्नं प्रयोजनं वर्तते। अतः एवं रीत्या तस्य पूर्वनिपातः कर्तव्यः। अतः अल्पाच्तरमित्युच्यते तादृशपाखण्डवादं पुरस्कृत्य इति चेत् तथा नास्ति।
भाष्ये एतादृशानि उदाहरणानि सुतरान्न सन्ति, न च काशिकायां प्राचीनैः एतादृशानि उदाहरणानि सन्ति। आम्, शिवकेशवौ इत्यत्र अपि व्यवस्था भवितुम् अर्हति अल्पाच् तरम् इत्यनेन सूत्रेण, तत्र तु संशयः नास्ति। यतः शिव इति अल्पाच् तरत्वं भजते, अतः तस्य पूर्वनिपातः भवति। परन्तु एतादृश पाखण्डवाद जनितस्य उदाहरणस्य निर्माणाय इदं सूत्रम् उक्तम् इति तु नास्ति। अतः एव केचन कथयन्ति यत् तत्र कौमुदी ग्रन्थः यः वर्तते, यद्यपि बहुत्र सर्वत्र न्यूनताः तु सर्वत्रापि भवन्ति, अस्माभिः पूर्वं बहुत्र न्यूनताः अपि दृष्टाः। क्वचित् वार्तिकेन भाष्ये उक्तमपि भाष्ये अनुक्तमपि वाग्रहणं करोति, भाष्यविरुद्धम् उदाहरणं साधयति, तत्र नागेशः खण्डयति एतं कं दीक्षितमहोदयम्। परन्तु एतादृशपङ्क्तयः व्याख्यातृभिः अपि याः उच्यमानाः सन्ति ताः वस्तुतः सिद्धान्तविरुद्धत्वात् त्याज्याः इत्येव अस्माकम् अभिप्रायः। तथापि भवतु, व्याख्यात्रा लिखितम् इति चेत् अस्माभिः समन्वयनं कृत्वा तस्य व्याख्यानं क्रियमाणं वर्तते, तावदेव। इतः सर्वमपि ग्राह्यं यथावत् तत्तु अध्येतरि वर्तते, सः विषयस्तु भवतु। नाम अग्रे गच्छामः। यदि तु कथयति, इदानीं तत्र स्वार्थे तरप्रत्ययः यः स्वीकृतः तद्विषये कथयति। नाम यदि तु द्विवचन विभज्योपपदे तरवीयसुनु इति अतिशयार्थे तरप् स्यात्, नाम तत्र अतिशयार्थे तरप् अस्ति, स्वार्थे तरपं न स्वीकुर्मः, अतिशयार्थे तरपमेव स्वीकुर्मः इति तरप् स्यात्, तदा धवखदिरपलाशाः इत्यत्र बहुषु न स्यात् इति प्राञ्चः। नाम एवं रीत्या प्राञ्चः विद्वांसः कथयन्ति इत्यर्थः। यतः यदि द्विवचन विभज्योपपदे इत्यनेन तरप्रत्ययः कृतः तर्हि तस्य प्रवृत्तिः कुत्र भवति? यदा द्वयोः मध्ये कस्यचित् अतिशयेन एकस्य अस्माभिः निर्धारणं कर्तव्यं भवति, विभागः कर्तव्यः भवति, तदा एव सः प्रत्ययः भवति द्विवचन विभज्योपपदे इति। तथा चेत् द्वयोः मध्ये तु वयम् एकस्य कस्यचित् विभागं कर्तुं शक्नुमः अल्पाच्कतया, परन्तु यत्र बहवः सन्ति तत्र तर्हि अल्पाच्तरम् इत्यस्य प्रवृत्तिः न भविष्यति। यथा धवश्च, खदिरश्च, पलाशाश्च, एवं खलु। अतः तत्र तु द्वौ न स्तः, द्वे पदे न स्तः, तत्र तु त्रीणि पदानि सन्ति। अतः तादृशसन्दर्भे नाम अल्पाच्तरम् इत्यत्र यदि तरप् तत्र द्विवचन विभज्योपपदेन इत्यनेन स्वीकृतः तर्हि अव्यवस्था भविष्यति। यतः द्वयोः एव पदयोः मध्ये तेन अतिशायितायां गम्यमानायां कस्यचित् एकस्य विभागः कर्तव्यः इत्युच्यते। केन? द्विवचन विभज्योपपदेन इत्यनेन विधीयमानेन तरपा। तथा चेत् धवश्च, खदिरश्च, पलाशाश्च इत्यत्र तु बहवः सन्ति। द्विवचन विभज्योपपदे इत्यनेन विधीयमानाय तरपे तु द्वौ एव कौचिदपेक्षितौ स्तः। अतः बहुषु एषु तर्हि निर्णयः कर्तुं न शक्नुयात् यत् कस्य पूर्वनिपातः स्यात्। बहुषु नाम धवश्च, खदिरश्च, पलाशाश्च। अतः तत्रापि निर्णयः भवतु एतदर्थम् अल्पाच्तरम् इत्यत्र तत्र अतिशायार्थपरः तरप् न स्वीकर्तव्यः, अर्थात् द्विवचन विभज्योपपदे तरवीयसुनु इत्यनेन विहितः तरप् न स्वीकर्तव्यः, अपि तु स्वार्थिकः एव तरप् स्वीकर्तव्यः। स च स्वार्थिकः तरप् अल्पाच्तरम् इत्यत्र निपातनवशात् एव ज्ञातव्यः इत्यर्थः। एतस्य एव विषयस्य समर्थनम्
अतः तत्त्वबोधिनिकारः अपि कुर्वन्नस्ति। पश्यन्तु किं कथयति। अतएव निपातनात् स्वार्थे तरप् कुत्वचुत्वयोः अभावश्च। यदि तु प्रकर्षे तरप् स्यात्, प्रकर्षे नाम द्विवचन विभज्योपपदे तरवीयुसुनो इति प्रकर्षे यदि तरप् स्यात् तदा द्वयोः एव नियमः स्यात्। प्रकर्षः नाम अतिशायिता, तर्हि द्वयोः एव पदयोः नियमः स्यात्। द्विवचनान्तोपपदत्वविषये एव तर्पः विधानात् केन द्विवचन विभज्योपपदे तरवीयुसुनो इत्यनेन। ततश्च धवखदिरपराशाः इत्यादौ बहुषु नियमो न स्यात् इति तत्त्वबोधिनिकारेण अपि सः विषयः स्वीकृतः वर्तते। तत्त्वबोधिनिकारः प्रौढमनोरमाम् आश्रयते, अतः कदाचित् प्रौढमनोरमाम् अपि एवं रीत्या तत्र स्वार्थिकः तरप् एव यथा प्राचीनेन अङ्गीकृतः वर्तते तद्वदेव स्वीक्रियमाणः स्यात्। नागेशस्तु किमपि अत्र अन्यथा प्रतिपादयति, तस्यापि स्वकीयं मतं स्यात्। तदर्थं वयं शब्देन्दुशेखरं द्रष्टुं शक्नुमः। सः किं कथयति, शेखरविषये किं कथयति व्याख्याता बालमनोरमाकारः इति चेत्, शब्देन्दुशेखरे तु प्रकर्षार्थक एव अयं तरप् इति स्थितम्। तत्र तु अयं तरप् प्रकर्षार्थकः नाम द्विवचन विभज्योपपदे तरवीयुसुनो इत्यनेन विधीयमानः एव अयं तरप्। तर्हि तत्र तेन कया युक्त्या बहुषु अपि पदेषु पूर्वनिपातः साध्यते इति तु तदर्थं तु शेखरः एव द्रष्टव्यः। सद्यः वयं शेखरं द्रष्टुं तु न गच्छन्तः स्मः। कुतः? अस्माकं प्रयोजनं सिद्धम् अस्ति सद्यः, नाम कौमुद्याः मूलस्य अवगमनाय अस्माकं प्रयोजनं सद्यः सिद्धं वर्तते। इतोपि अधिकजिज्ञासायै नागेश युक्तेः परिज्ञानाय शेखरग्रन्थः अस्माभिः द्रष्टुं शक्यते, यदि समयः अस्ति, भवताम् इच्छा च यदि वर्तते तर्हि भवतु। नाम सद्यः वयम् एतावन्तं विषयं पठित्वा अग्रे गच्छन्तः स्मः। अग्रे अत्र वार्तिकं पठ्यते। वार्तिकम् एवं वर्तते। ऋतुनक्षत्राणां समाक्षराणामानुपूर्व्येण इति। इदानीं द्वन्द्वे ऋतुवाचिनः ये शब्दाः वर्तन्ते, नक्षत्रवाचिनश्च ये शब्दाः वर्तन्ते, तेषां शब्दानां पूर्वनिपातविषयिणी व्यवस्था अस्ति उच्यमाना। समीचीनम्। आदौ अस्माभिः वार्तिकस्य पदच्छेदः द्रष्टव्यः, ततः वार्तिकस्य अर्थः कर्तव्यः। किं कथयति? ऋतुनक्षत्राणां, ऋतवश्च नक्षत्राणि च, ऋतुनक्षत्राणि तेषां, ऋतुनक्षत्राणाम् एवं रीत्या षष्ठीविभक्तेः बहुवचनं भवति। समाक्षराणां, समानि अर्थात समानानि, समशब्दः समानार्थे, समानि अथवा समसंख्याकानि वर्तन्ते अक्षराणि येषां ते समाक्षराणि, तेषां समाक्षराणाम् इति। समाक्षराणाम् इति ऋतुनक्षत्राणाम् इति पदस्य विशेषणपदं वर्तते। आनुपूर्व्येण इति तृतीया विभक्तेः एकवचनं भवति। आनुपूर्व्याः भावः आनुपूर्व्यं, तेन आनुपूर्व्येण इति। वार्तिकस्य अर्थः पश्यन्तु व्याख्याम्। समानसंख्याचकानां, समानसंख्याः अचः वर्तन्ते येषां ते समानसंख्याच, येषां तानि समानसंख्याचकानि, तेषां समानसंख्याचकानां। केषां समानसंख्याचकानाम् इति चेत् ऋतूनाम्, अपि च नक्षत्राणां, नाम ऋतुषु ऋतुवाचकाः ये शब्दाः सन्ति ते यदि समानसंख्याचकाः सन्ति तर्हि, अथवा नक्षत्रवाचकाः शब्दाः ये सन्ति ते यदि शब्दाः समानसंख्याचकाः सन्ति तर्हि द्वन्द्वे नाम द्वन्द्वसमासे कर्तव्ये आनुपूर्व्येण अर्थात क्रमेण, यथा तेषां क्रमः वर्तते,
निपातः वक्तव्यः इत्यर्थः। पूर्वनिपातः परनिपातो वा वक्तव्यः इत्यर्थः। नाम तेषां क्रमे ऋतूनां क्रमे यः प्रथमस्थाने वर्तते, एवं खलु। यथा ऋतूनां क्रमं भवन्तः जानीयुः, ऋतूनां कश्चन क्रमविशेषः वर्तते। यथा एकशब्दात् परम् एक इति संख्यातः परं द्वि इति संख्या आयाति, द्विसंख्या आयाति, तद्वदेव ऋतुषु अपि कश्चन क्रमः वर्तते। आदौ हेमन्त ऋतुः, ततः शिशिर ऋतुः, ततः वसन्त ऋतुः, ततः ग्रीष्म ऋतुः, ततः वर्ष ऋतुः, ततः शरद ऋतुः। एवं रीत्या षण्णां ऋतूनां कश्चन क्रमः वर्तते। प्रथमतया हेमन्त ऋतुरेव, ततः शिशिर ऋतुरेव, ततः वसन्त ऋतुरेव। वसन्तः पूर्वं शिशिरः अनन्तरम् इति न भवति। एवमेव वसन्तानन्तरं ग्रीष्म ऋतुरेव भवति, ग्रीष्मः पूर्वं वसन्तः अनन्तरम् इति न भवति। कुतः? कालचक्रः तथा, कालचक्रं तथा भवति। एवं ग्रीष्म ऋतोः परम् एव वर्ष ऋतुः आयाति। वर्ष ऋतुः आदौ, ततः ग्रीष्म ऋतुः इति न भवति। कुतः? सृष्टिचक्रं तथा वर्तते। एवमेव नक्षत्राणि यानि सन्ति, 27 नक्षत्राणि, तत्रापि कश्चन क्रमः वर्तते। अश्विनी, भरणी, कृतिका, रोहिणी, मृगशिरा, आर्द्रा, पुनर्वसु, पुष्या, आश्लेषा, एवम् इत्यादि रूपेण। अतः तत्रापि नक्षत्राणां कश्चन क्रमः वर्तते। भरणी नक्षत्रं पूर्वं नागच्छति, आदौ अश्विनी नक्षत्रमेव आगच्छति, तदनन्तरं भरणी इति नक्षत्रम् आयाति। तर्हि कश्चन क्रमविशेषः तत्र वर्तते इति कृत्वा वार्तिकेन किमुच्यते? नाम तेषां यदि द्वन्द्वः कर्तव्यः, मिथः, ऋतुवाचकानां शब्दानां नक्षत्रवाचकानां च शब्दानां यदि द्वन्द्वसमासः वक्तव्यः, तर्हि तत्र यदि तानि ऋतुवाचकानि अथवा नक्षत्रवाचकानि शब्दस्वरूपाणि समानसंख्याकानि यदि विद्यन्ते, तर्हि तत्र आनुपूर्व्येण एव, नाम क्रमेण एव तत्र पूर्वनिपातः परनिपातश्च शब्दानां ज्ञातव्यः। यः प्रथम स्थाने भविष्यति अथवा आद्य स्थाने यः भवति, सः आद्य स्थाने स्थास्यति द्वन्द्वे। यः परस्थाने अस्ति, तस्य परस्थानम् एव द्वन्द्वे अपि भविष्यति इत्यर्थः। विशेषस्तु उदाहरणे स्पष्टी भविष्यति। ऋतुवाचकानाम् उदाहरणं ददाति। किम्? हेमन्त शिशिर वसन्ताः, हेमन्तश्च शिशिरश्च वसन्तश्च, हेमन्त शिशिर वसन्ताः इति। अतः वयं जानीमः हेमन्त अनन्तरं हेमन्त ऋतोः अनन्तरं शिशिर ऋतुः आयाति, ततः अनन्तरं वसन्त ऋतुः आयाति। अतः आनुपूर्वेण क्रमेण एव येषां तत्र निपातव्यवस्था, प्रयोगव्यवस्था ज्ञातव्या। हेमन्त ऋतोः प्रथमः क्रमः इति कृत्वा प्रथमतया एव तस्य प्रयोगः। शिशिर ऋतोः ततः परं क्रमः वर्तते, अतः ततः परं तस्य प्रयोगः। एवं वसन्त ऋतोः ततः परं प्रयोगः वर्तते चेत् ततः तस्य अन्ते अत्र द्वन्द्वे प्रयोगः भविष्यति। एवं खलु कथयति व्याख्याता। त्रयाणां ऋतूनाम् आनुपूर्व्यं लोकप्रसिद्धम्। लोके प्रसिद्धम् अस्ति एतेषां ऋतूनाम् आनुपूर्व्यं नाम क्रमः। अपि च लोकप्रसिद्धमपि प्रकृतिचक्रसिद्धम् अपि। प्रकृतौ तथा दृश्यते, प्रकृतेः कालचक्रे तथा दृश्यते यत् तत्र हेमन्तात् परं शिशिरः, शिशिरात् परं च वसन्तः आगच्छति। अतः वयम् अत्र द्वन्द्वे शिशिरं पूर्वं प्रयोक्तुं न शक्नुमः, वसन्तं वा पूर्वं प्रयोक्तुं न शक्नुमः। एवमेव षण्णां ऋतूनां यदि तत्र द्वन्द्वः कर्तव्यः, तर्हि तत्र हेमन्त शिशिर वसन्त ग्रीष्म वर्षा शरदः एवमेव तत्र वक्तव्यः समासः द्वन्द्वे। क्रमेण एव तत्र निपातव्यवस्था इत्यर्थः। कथयति
अग्रे एवं कृत्तिकादि नक्षत्राणामपि नक्षत्रेषु अपि एषा व्यवस्था उक्ता खलु। अतः उदाहरति मूले किं पश्यन्तु। कृत्तिकारोहिण्यौ, कृत्तिका च रोहिणी च कृत्तिकारोहिण्यौ इत्येव। रोहिणीं पूर्वं प्रयोक्तुं न शक्नुमः, रोहिणी कृत्तिके इति प्रयोक्तुं न शक्नुमः। कुतः? यतः नक्षत्राणां यः क्रमः वर्तते तस्मिन् क्रमे कृत्तिका नक्षत्रं पूर्वम् आयाति, रोहिणी नक्षत्रं परम् आयाति। अतः अश्विनी भरणी कृत्तिका रोहिणी इत्येवं यदा वयं पश्यामः नक्षत्राणि तदा रोहिणी परतः आयाति। अतः एवमेव अश्विनी भरण्यौ, भरणी कृत्तिका, भरणी कृत्तिके इति, कृत्तिका रोहिण्यौ रीत्या क्रमेण एव तत्र अस्माभिः प्रयोक्तव्यम्। अश्विनी भरणी कृत्तिका रोहिण्यः एवं वा बहुनामपि द्वन्द्वः तत्र कर्तुं शक्यते। अतः एतादृशं क्रमं पुरस्कृत्य नक्षत्रवाचकेषु शब्देषु अपि च ऋतुवाचकेषु शब्देषु द्वन्द्वे निपातव्यवस्था एतेन वार्तिकेन ज्ञातव्या ऋतुनक्षत्राणां समाक्षराणाम् आनुपूर्व्येण इति। समीचीनम्। तत्र इदानीं प्रत्युदाहरणं विचार्यते, अस्य वार्तिकस्य प्रत्युदाहरणं विचार्यते। पृच्छति, किं पृच्छति? मूले पश्यन्तु। समाक्षराणां किम्, नाम तेषु समाक्षरत्वमपि अपेक्षितम्। पूर्वं यद् मया उक्तं किम्, यत् हेमन्त शिशिर वसन्त ग्रीष्म वर्ष शरद, तथा न, तेषु समाक्षरत्वमपि अपेक्षितम्। नाम तेषु ऋतुवाचकेषु शब्देषु, तेषु च नक्षत्रवाचकेषु शब्देषु समानसंख्याकानि अक्षराणि अपि भवेयुः। यथा पश्यन्तु, हेमन्त कति अक्षराणि सन्ति? 3 अक्षराणि सन्ति। तत्र च समाक्षरेण तत्र अक्षरपरिगणनं स्वरैः कर्तव्यम्। यद्यपि वर्णान् परिगणयामः यदि, वर्णास्तु न्यूनाधिक्यं कदाचित् प्राप्नुयुः। अक्षरपरिगणनं स्वरेण कर्तव्यम्। एवं खलु? अतः पश्यन्तु, हेमन्तशब्दे अक्षरत्रयं नाम स्वरत्रयं वर्तते, हेमन्त इति। शिशिर इत्यत्रापि वसन्त इत्यत्रापि, अतः एतेषां समानाक्षरत्वं वर्तते। स्वरैरेव परिगणनं, न तु व्यञ्जनैः। व्यञ्जनैः परिगणनं यदि क्रियेत तर्हि तु हेमन्त इत्यत्र अधिकानि, व्यञ्जनसहितं यदि परिगणनं क्रियेत तर्हि तु हेमन्त इत्यत्र अधिकानि अथवा वसन्त इत्यत्र अधिकानि अक्षराणि स्युः, शिशिर इत्यत्र तु न्यूनानि स्युः। श इ र अ षट् भवन्ति व्यञ्जनसहिताः। अत्र व्यञ्जनसहितानि अक्षराणि षट् भवन्ति। एवं वसन्ताः इत्यत्र व अ स अ न त आ अत्र 7 भवन्ति। एवं ह ए म अ न त अ हेमन्त इत्यत्रापि अधिकानि भवन्ति। अतः व्यञ्जनसहिताक्षर परिगणनं न, परन्तु स्वर यथा मात्रा परिगणनं छन्दस्सु कुर्मः खलु, तद्वद् अत्रापि परिगणनं कर्तव्यम्। अतः तत्र हेमन्त शिशिर वसन्ताः इत्यादौ कृत्तिकारोहिणी इत्यादौ च समानाक्षराणि सन्ति, अतः एव तत्र आनुपूर्व्यम् आश्रीयते। यदि समानाक्षराणि न सन्ति तर्हि तु तत्र एषा व्यवस्था न प्रवर्तते। यथा उदाहरणाय ग्रीष्म वसन्तौ इति। खलु? ग्रीष्म वसन्तौ इति नाम कथयति अधः व्याख्याता, विषमाक्षरत्वान्न वसन्तस्य पूर्वनिपातः, किन्तु अल्पाच्त्वादेव ग्रीष्म शब्दस्य पूर्वनिपातः। पश्यन्तु, आनुपूर्व्ये ऋतूनाम् आनुपूर्व्यां वसन्त ऋतुः पूर्वमागच्छति, ग्रीष्म ऋतुः
अनन्तरम् आगच्छति। तथापि ग्रीष्म वसन्तौ इति द्वन्द्वे वसन्त शब्दस्य पूर्वनिपातः न भवति। कुतः? यतः ग्रीष्म इति शब्दे वसन्त इति शब्दे च समाक्षरत्वं नास्ति। ग्रीष्म इत्यत्र अक्षरद्वयमेव अस्ति, इ अ, अच्द्वयमेव अस्ति। वसन्तौ इत्यत्र तु अक्षरत्रयं वर्तते, नाम तत्र स्वरत्रयं वर्तते खलु। अतः प्रकृते ग्रीष्म शब्दस्य एव तत्र पूर्वनिपातः भवति, न तु वसन्त शब्दस्य पूर्वनिपातः भवति। तच्च केन? अल्पाचतरम् इत्यनेन। यतः ग्रीष्म शब्दे अल्पीयांशः अचः वर्तन्ते वसन्त शब्दापेक्षया, अतः तस्य पूर्वनिपातः भवति इत्यर्थः। एवं खलु। अतः ग्रीष्म वसन्तौ इत्यत्र अल्पाचतरत्वात् ग्रीष्म इत्यस्य एव पूर्वनिपातः भवति। अपि च समानाक्षरत्वम् उभयोः नास्ति। ग्रीष्म इत्यत्र अक्षरद्वयं नाम अच्द्वयम् अस्ति, वसन्त इत्यत्र तु अच्त्रयम् अस्ति। अतः ऋतुनक्षत्राणां समानाक्षराणाम् आनुपूर्वेण इति असौ नियमः अत्र न प्रवर्तते इत्यर्थः। भवतु नाम इति एतावान् विषयः एतद्वार्तिकस्थः। इदानीं वयम् अग्रिमं वार्तिकं पश्यामः। अग्रे वार्तिकमस्ति लघ्वक्षरं पूर्वम् इत्यस्ति। कथयति अवार्तिकस्य पदपरिचयं पश्यन्तु। लघ्वक्षरं प्रथमान्तं वर्तते, प्रथमाविभक्तेः एकवचनं वर्तते। पूर्वं, पूर्वमिति अपि प्रथमाविभक्तेः एकवचनम् एव वर्तते। लघ्वक्षरं, लघु अक्षरम् अर्थात् अच्, अक्षरम् इत्यनेन अच् इत्येव गृह्यते। लघु अक्षरम् अर्थात् अच् यस्य तद् लघ्वक्षरम्, तद् द्वन्द्वे पूर्वं प्रयोज्यम् इति वक्तव्यम् इत्यर्थः। समीचीनम्। उदाहरणं कुशकाशमिति। कुशकाशं, कुशन तत्र समाहारद्वन्द्वः वर्तते, अतः कथयति अग्रे समाहारद्वन्द्वोऽयम्। कुशश्च काशश्च समाहारद्वन्द्वविवक्षायां कुशकाशम् इति भवति। समीचीनम्। तर्हि उभयोः मध्ये पश्यन्तु किं लघ्वक्षरं वर्तते इत्येतत् कुश इति शब्दः, कुश इति पदं लघ्वक्षरं वर्तते। ककारोत्तरवर्ती अकारः अपि लघुसंज्ञकः वर्तते। ह्रस्वस्वरस्य लघुसंज्ञा भवति खलु, भवन्तः जानन्ति। ह्रस्वं लघु इति पठितम् अस्ति भवद्भिः संज्ञा प्रकरणे। काशम् इति तु सर्वात्मना लघ्वक्षरं नास्ति। कुतः? यतः तत्र दीर्घाक्षरम् आकारः इति श्रूयते। परन्तु तत्रापि शकारोत्तरवर्ती अकारः लघुसंज्ञकः अस्ति एव खलु। अतः काश इत्यपि लघ्वक्षरं भवितुम् अर्हति खलु इत्यत् सत्यं, परन्तु तादृशं लघ्वक्षरमत्र न विवक्षितं यत् लघ्वक्षरे सति दीर्घाक्षरमपि भवतु। न, प्रकृतवार्तिके तादृशमेव लघ्वक्षरम् अपेक्षितं यत् सर्वात्मना सर्वेपि तत्र विद्यमानाः स्वराः लघुरूपाः एव स्युः। कुश काश अनयोः मध्ये कुश इति शब्दः एव सर्वात्मना लघ्वक्षरः वर्तते। काश इति शब्दस्तु सर्वात्मना लघ्वक्षरः नास्ति, यतः तत्र एकः दीर्घोऽपि श्रूयमाणः अस्ति। अतः समीचीनम्। अतः कुश इति शब्दस्य एव तत्र पूर्वनिपातः भवति। अतः कुशकाशम् इत्येव भवति, काशकुशम् इति तु न भवति। समीचीनम्। महती काचित् व्यवस्था वर्तते द्वन्द्वे पूर्वनिपातविषये। अतः एतां सर्वामपि व्यवस्थां मनसि कृत्य ततः परम् अस्माभिः निर्णयः स्वीकर्तव्यः भवति। आम्, द्वन्द्वे अस्य पूर्वप्रयोगः कर्तव्यः, अस्य परतः प्रयोगः कर्तव्यः इति। भवतु नाम इति एतावान् विशेषः अस्मिन् वार्तिके वर्तते। इदानीं वयम् अग्रिमं वार्तिकं पठिष्यामः। अभ्यरहितञ्च। वार्तिके द्वे पदे स्तः।
अभ्यर्हितम् इति एकं पदम्, च इति अपरं पदम्। तत्र अभ्यर्हित इत्यस्य शब्दस्य अर्थः भवति श्रेष्ठः, पूज्यः वा। कः अर्थः वार्तिकस्य चेत् द्वन्द्वे अभ्यर्हितं यत् भवति, अभ्यर्हित वाचकं यत् शब्दस्वरूपं भवति तद्वा, अथवा श्रेष्ठः उभयोः पदयोः अथवा उभयोः शब्दयोः अथवा द्वन्द्वे विद्यमानेषु शब्देषु यः श्रेष्ठः भवति तस्य श्रेष्ठस्य पूर्वं प्रयोगः कर्तव्यः इत्यर्थः। अतः एव व्याख्याता कथयति श्रेष्ठः पूर्वः प्रयोज्यः इति वक्तव्यम् इत्यर्थः। कस्य? अभ्यर्हितञ्च इत्यस्य वार्तिकस्य। उदाह्रियते किम्? तापसपर्वतौ इति। तापसश्च पर्वतश्च, तापसपर्वतौ, अनयोः मध्ये यः श्रेष्ठः तस्य पूर्वनिपातः भवति। अनयोः मध्ये तापसः श्रेष्ठः भवति, अतः तस्य पूर्वनिपातः भवति। तापसः अभ्यर्हितः भवति, अतः तस्य पूर्वनिपातः भवति। एवं खलु? कथयति कथं तस्य श्रेष्ठत्वम् इति व्याख्याता प्रतिपादयति। किं प्रतिपादयति? पर्वतस्य स्थावरजन्मतया तापसस्य तदपेक्षया अभ्यर्हितत्वं बोध्यम्। स्थावरजन्मानः ये भवन्ति तेषां श्रेष्ठत्वं न भवति। एवं खलु? स्थावर इति शब्दस्य कः अर्थः इति चेत् तत्र पर्वतः इत्यपि अर्थः अस्ति एव, अपि च अचलवस्तु यत्किमपि, यत् जङ्गमत्वं यस्य न भवति, यत् चलायमानं न भवति, एकत्रैव तिष्ठति। अतः पर्वतः श्रेष्ठः नास्ति। कस्य अपेक्षया? तापसापेक्षया। तापसस्य अधिकं श्रेष्ठत्वं भवति इति कृत्वा तस्य प्रकृते पूर्वनिपातः भवति। कथयति भाष्ये तु मातापितरौ इत्युदाहृतम् खलु। भाष्यस्य एव अनुकरणं कृत्वा वृत्तिकारेण अपि इदमेव उदाहरणं तत्र प्रदत्तम्। भाष्ये तु मातापितरौ इत्युदाहृतम्। तत्र अभ्यर्हितत्वं मातुः भवति। कस्य? पितुः अपेक्षया। कस्य अपेक्षया? पितुः अपेक्षया। अतः तत्र श्रेष्ठत्वम् अधिकं, पूज्यत्वम् अधिकं मातुः भवति इति कृत्वा तस्याः द्वन्द्वे पूर्वनिपातः भवति। अभ्यर्हितञ्च इति वार्तिकद्वारा। कथयति अग्रे गर्भधारणपोषाभ्याम् पितुः माता गरीयसी इत्यादि स्मृतेः इति तदाशयः। स्मृतिवचनं कथयति भोः मातुः कार्यं सरलं नास्ति। गर्भस्य धारणं, ततः परं तस्य पोषणं, ततः परम् अतीव कष्टं सोढ्वा शिशोः कृते जननदानम्। अतः मातुः गरीयस्त्वं भवति, श्रेष्ठाधिक्यं भवति। अतः तस्याः अभ्यर्हितत्वात् पूर्वनिपातः भवति। अतः भाष्ये एवं रीत्या उदाहरणं दृश्यते, उदाहृतम्। समीचीनम्। अत्र केचन विचाराः इतोपि सूत्रे सन्ति अवशिष्टाः। तान् विचारान् वयम् अग्रिमे पाठे विचारयिष्यामः। अद्य तावत् एतावन्तमेव विचारम् अद्य अस्माभिः विचारितम्।
अत्रैव वयम् अद्य मङ्गलम् कुर्मः। एतम् पाठम् च उपसंहरामः। नित्रयम् नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयम् विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।